शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। अस्य श्रीकन्यका परमेश्वरी सहस्रनामस्तोत्रमहामन्त्रस्य समाधिऋषिः श्रीकन्यका परमेश्वरी देवता अनुष्टुप्छन्दः वं बीजं स्वाहा शक्तिः सौभाग्यमिति कीलकं। श्रीकन्यका परमेश्वरी प्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानं वन्दे सर्वसुमङ्गलरूपिणीं वन्दे सौभाग्यदायिनीं वन्दे करुणामयसुन्दरीं वन्दे कन्यका परमेश्वरीं वन्दे भक्तरक्षणकारिणीं वासवीं वन्दे श्रीमन्त्रपुरवासिनीं वन्दे नित्यानन्दस्वरूपिणीं वन्दे पेनुकोण्डापुरवासिनीं। ॐ श्रीकन्यका कन्यकाम्बा कन्यका परमेश्वरी कन्यका वासवी देवी माता वासवकन्यका मणिद्वीपादिनेत्रा च मङ्गला मङ्गलप्रदा गौतमी तीरभूमिस्था महागिरिनिवासिनी सर्वमन्त्रात्मिका चैव सर्वयन्त्रादिनायिका सर्वतन्त्रमयी भद्रा सर्वमन्त्रार्थरूपिणी सर्वज्ञा सर्वगा सर्वा ब्रह्म विष्णुशिवार्चिता नव्या दिव्या च सेव्या च भव्या सव्या सतव्यया चित्रघण्टमदच्छेत्री चित्रलीलामयी शुभा वेदातीता वराश्रीदा विशालाक्षी शुभप्रदा शुभश्रेष्ठिसुता ईशा विश्वा विश्वम्बरावनी कन्या विश्वमयी पुण्या गण्या च रूपसुन्दरी सगुणा निर्गुणा चैव निर्द्वन्द्वा निर्मला नगा सत्या सत्यस्वरूपा च सत्या सत्यस्वरूपिणी चराचरमयी चैव योगनिद्रासु योगिनी नित्यधर्मा निष्कळङ्का नित्यधर्मपरायणा कुसुमश्रेष्ठिपुत्री च कुसुमालयभूषणा कुसुमाम्बा कुमारी च विरूपाक्षसहोदरी कर्ममयी कर्महन्त्री कर्मबन्धविमोचनी शर्मदा बलदा निष्ठा निर्मला निस्तुलप्रभा इन्दीवरसमानाक्षी इन्द्रियाणां वशङ्करी कृपा सिन्धुकृपावार्ता मणिनूपुरमण्डिता त्रिमूर्तिपदवीधात्री जगद्रक्षणकारिणी सर्वभद्रस्वरूपा च सर्वभद्रप्रदायिनी मणिकाञ्चनमञ्जीरा ह्यरुणाङ्घ्रिसरोरुहा शून्यमध्या सर्वमान्या धन्यानन्या समाद्भुता विष्णुवर्धनसम्मोहकारिणी पापहारिणी सर्वसम्पत्करी सर्वरोगशोकनिवारिणी आत्मगौरवसौजन्यबोधिनी मानदायिनी मानरक्षाकरी माता भुक्तिमुक्तिप्रदायिनी शिवप्रदा निस्समा च निरतिका ह्यनुत्तमा योगमाया महामाया महाशक्तिस्वरूपिणी हरिवर्गापहारिणी भानुकोटिसमप्रभा मल्ली चम्पकगन्धाढ्या रत्नकाञ्चनभूषिता चन्द्रचूडा शिवमयी चन्द्रबिम्बसमानना रागरूपकपाषाढ्या मृगनाभिविशेषका अग्निपूजा चतुर्भुजा नासा चाम्पेयपुष्पका नासा मौक्तिकसुज्ज्वाला कुरुविन्दकपोलका इन्दुरोचिस्मिता वीणा वीणास्वरनिवासिनी अग्निशुद्धा सुकाञ्चिता गूढगुल्पा जगन्मयी मणिसिंहासनस्थिता करुणामयसुन्दरी अप्रमेया स्वप्रकाशा शिष्टेष्टा शिष्टपूजिता चिच्छक्तिश्चेतनाकारा मनोवाचामगोचरा चतुर्दशविद्यारूपा चतुर्दशकलामयी महाचतुष्षष्टिकोटियोगिनी गणसेविता चिन्मयी परमानन्दा विज्ञानगणरूपिणी ध्यानरूपा ध्येयरूपा धर्मा धर्मविवर्जिता चारुरूपा चारुहासा चारुचन्द्रकलाधरा चराचरजगन्नेत्रा चक्रराजनिकेतना ब्रह्मादिसृष्टिकर्त्री च गोत्री तेजस्वरूपिणी भानुमण्डलमध्यस्था भगवती सदाशिवा। ब्रह्माण्डकोटिजननी पुरुषार्थप्रदाम्बिका। आदिमध्यान्तरहिता हरिब्रह्मेश्वरार्चिता। नारायणी नादरूपा सम्पूर्णा भुवनेश्वरी। राजराजार्चिता रम्या रञ्जनी मुनिरञ्जनी। कल्याणी लोकवरदा करुणारसमञ्जुला। वरदा वामनयना महारागी निरीश्वरी। रक्षाकरी राक्षसग्नि दुष्टराजमदापहा। विधात्री वेदजननी राका चन्द्रसमानना। तन्त्ररूपा तन्त्रिणी च तन्त्रवेद्या तपस्विनी। शास्त्ररूपा शास्त्राधारा सर्वशास्त्रस्वरूपिणी। रागपाशा मनश्याभा पञ्चभूतमयी तथा। पञ्चतन्मात्रसायका क्रोधाकाराङ्कुशाञ्चिता। निजकान्तिपराजण्डा मण्डला भानुमण्डला। कदम्बमयताटङ्का चाम्बेय कुसुमप्रिया। सर्वविद्याङ्कुराकारा दन्तपङ्क्तिद्वयाञ्चिता। सरसालापमाधुरी जितवाणी विपञ्चिका। ग्रैवेयमणिभूषिता कूर्मपृष्ठपदद्वया। नखकान्तिपरिच्छिन्ना कामिनी कामरूपिणी। मणिकिङ्किणिका दिव्या रसनादामभूषिता। रम्बा सम्भमनोज्ञा च मार्दवोरुद्वयान्विता। पदशोभाजिताम्भोजा महागिरिपुरीश्वरी। देवरत्नगृहान्तस्था सर्वज्ञा ज्ञानमोचना। महापद्मासनस्था च कदम्बवनवासिनी। निजांशभोगसरोल्लसित लक्ष्मी गौरी सरस्वती। मञ्जुकुञ्जन्मणिमञ्जीरालङ्कृतपदाम्बुजा। हंसिकामन्दगमना महासौन्दर्यवारदी। अनवद्यारुणागण्या गण्या दुर्गुणदूरका। सम्पद्दात्री सौख्यदात्री करुणामयसुन्दरी। अश्विनी देवसन्तुष्टा सर्वदेवसुसेविता। गेयचक्ररतारूढा मन्त्रिण्यम्बा समर्चिता। कामदानवद्याङ्गी देवर्षि स्तुतवैभवा। विघ्नयन्त्रसमोभेदा करोत्यन्नैकमाधवा। सङ्कल्पमात्रनिर्दूता विष्णुवर्धनमर्दिनी। मूर्तित्रय सदा सेवा समयस्सा निरामया। मूलाधारा भवापारा ब्रह्मग्रन्थिविभेदिनी। मणिपूरान्तरावासा विष्णुग्रन्थिविभेदिनी। आज्ञाचक्रगदामाया रुद्रग्रन्थिविभेदिनी। सहस्रारसमारूढा सुधासाराभिवर्षिणी। तटित्रेका समापासा षट्चक्रोपरिवासिनी। भक्तिवश्या भक्तिज्ञा भक्तरक्षणकारिणी। भक्तिप्रिया भद्रमूर्तिर्भक्तसन्तोषदायिनी। सर्वदा कुण्डलिनी अम्बा शारदा शर्मदा शुभा। साध्वी श्रीकर्युदारा च धीकरी शम्भुमानिता। शम्भुमानसिका माता शरच्चन्द्रमुखी तथा। शिष्टा शिवा निराकारा निर्गुणाम्बा निराकुला। निर्लेपा निस्तुला कन्या निरवद्या निरन्तरा। निष्कारणा निष्कळङ्का नित्यबुद्धा निरीश्वरा। नीरागारागमथनी निर्मदा मदनाशिनी। निर्ममा सममाया च अनन्या जगदीश्वरी। निरोगा निराबाधा च निजानन्दा निराशया। नित्यमुक्ता निगममा नित्यशुद्धा निरुत्तमा। निर्व्याधा व्याधिमथना निष्क्रिया निरुपप्लवा। निश्चिन्ता निरहङ्कारा निर्मोहा मोहनाशिनी। निर्बाधा ममताहन्त्री निष्पापा पापनाशिनी। अभेदा साक्षिरूपा च निर्भेदा भेदनाशिनी। निर्नाशा नाशमथनी पुष्कला लोभहारिणी। नीलवेणी निरालम्बा निरपाया भयापहा। निस्सन्देहा संशयज्ञी निर्भवा च निरञ्जिता। सुखप्रदा दुष्टदूरा निर्विकल्पा निरत्यया। सर्वज्ञाना दुःखहन्त्री समानाधिकवर्जिता। सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा। सर्वेश्वरी सर्वमयी सर्वतत्त्वस्वरूपिणी। महामाया महाशक्तिर्महासत्त्वा महाबला। महावीर्या महाबुद्धिर्महैश्वर्या महागतिः। मनोन्मणि महादेवी महापातकनाशिनी। महापूज्या महासिद्धिर्महायोगीश्वरेश्वरी। महातन्त्रा महामन्त्रा महायन्त्रा महासना। महायागक्रमाराध्या महायोगसमर्चिता। प्रकृतिर्विकृतिर्विद्या सर्वभूतहितप्रदा। शुचिस्वाहा हिरण्मयी धन्या सुता स्वदा तथा। मान्या श्रद्धा विबोधिता ब्रह्मविष्णुशिवात्मिका। दीप्ता कान्ता च कामाक्षी भावितानुग्रहप्रदा। शिवप्रिया रमानगा अमृतानन्दरूपिणी। लोकदुःखविनाशिनी करुणाधर्मवर्धिनी। पद्मिनी पद्मगन्धिनी सुप्रसन्ना सुनन्दिनी। पद्माक्षी पुण्यगन्धा च प्रसादाभिमुखी प्रभा। आह्लादजननी पुष्टा लोकमातेन्दुशीतला। पद्ममालाधराद्भुता अर्धचन्द्रविभूषिणी। आर्यवैश्यसहोदरी वैश्यसौख्यप्रदायिनी। तुष्टिपुष्टिः शिवारूढा दारिद्र्यविनाशिनी। शिवदात्री च विमला स्वामिनी प्रीतिपुष्कला। आर्या श्यामा सती सौम्या श्रीदा मङ्गलदायिनी। भक्तकोटिपरानन्दा सिद्धिरूपा वसुप्रदा। भास्करी ज्ञाननिलया ललिताङ्गी यशस्विनी। ऊर्जिता च त्रिकालज्ञा सर्वकालस्वरूपिणी। दारिद्र्यनाशिनी चैव सर्वोपद्रवहारिणी। अन्नदा चान्नदात्री च अच्युतानन्दकारिणी। अनन्ता अच्युता व्यक्ता व्यक्ता व्यक्तस्वरूपिणी। शारदम्बोजभद्राक्षी अजया भक्तवत्सला। आशा चाश्रिता रम्या च अवकाशस्वरूपिणी। आकाशमय पद्मस्था अनाद्या च द्वयोनिजा। अबला चागजा चैव आत्मजा चात्मगोचरा। अनाद्या चादिदेवी च आदित्यदयभास्वरा। कार्तेश्वरमनोज्ञा च कालकण्ठनिभस्वरा। आधारा चात्मदयिता अनीशा चात्मरूपिणी। ईशिका ईशा ईशानी ईश्वरैश्वर्यदायिनी। इन्दुसुता इन्दुमाता इन्द्रिया इन्दुमन्दिरा। इन्दुबिम्बसमानास्या इन्द्रियाणां वशङ्करी। एका चैव एकवीरा एकाकारैकवैभवा। लोकत्रयसुसम्पूज्या लोकत्रयप्रसूदिता। लोकमाता जगन्माता कन्यका परमेश्वरी। वर्णात्मा वर्णनिलया षोडशाक्षररूपिणी। काळीकृत्या महारात्रि मोहरात्रि सुलोचना। कमनीया कलाधारा कामिनी वर्णमालिनी। काश्मीरद्रवलिप्ताङ्गी काम्या च कमलार्चिता। माणिक्यभासालङ्कारा कनका कनकप्रदा। अम्बुग्रीवा कृपायुक्ता किशोरी च ललाटिनी। कालस्था च निमेषा च कालदात्री कलावती। कालज्ञा कालमाता च कन्यका क्लेशनाशिनी। कालनेत्रा कलावाणी कालदा कालविग्रहा। कीर्तिवर्धिनी कीर्तिज्ञा कीर्तिः सा कीर्तिदायिनी। सुकीर्तिता गुणातीता केशवानन्दकारिणी। कुमारी कुमुदाभा च कर्मदा कर्मभञ्जनी। कौमुदी कुमुदानन्दा कालाङ्गी कालभूषणा। कपर्दिनी कोमलाङ्गी कृपा सिन्धुकृपामयी। कञ्चस्था कञ्चवदना कूटस्था कुलरूपिणी। लोकेश्वरी जगद्धात्री कुशला कुलसम्भवा। चितज्ञा चिन्तितपदा चिन्तस्सा चित्स्वरूपिणी। चम्पकापमनोज्ञा च चारुचम्पकमालिनी। चण्डस्वरूपिणी चण्डी चैतन्यगणकेहिनी। चितानन्दा चिताधारा चिताकारा चितालया। चबला पाङ्गलतिका चन्द्रकोटिसुभास्वरा। चिन्तामणिगुणाधारा चिन्तामणिविभूषिता। भक्तचिन्तामणिलता चिन्तामणिसुमन्दिरा। चारुचन्दनलिप्ताङ्गी चतुरा चतुरानना। चत्रदा चत्रधारी च चारुचामरवीजिता। भक्तानां चत्ररूपा च चत्रछायाकृतालया। जगज्जीवा जगद्धात्री जगदानन्दकारिणी। यज्ञरता च जननी जपयज्ञपरायणा। यज्ञदा यज्ञफलदा यज्ञस्थानकृतालया। यज्ञभोक्त्री यज्ञरूपा यज्ञविघ्नविनाशिनी। कर्मयोगा कर्मरूपा कर्मविघ्नविनाशिनी। कर्मदा कर्मफलदा कर्मस्थानकृतालया। अकालुष्य सुचारित्रा सर्वकर्मसमञ्चिता। जयस्था जयदा जयत्री जीविता जयकारिणी। यशोदा यशसाम्राज्या यशोदानन्दकारिणी। ज्वलिनी ज्वालिनी ज्वाला ज्वलत्पावकसन्निभा। ज्वालामुखी जनानन्दा जम्बूद्वीपकृतालया। जन्मदा च जन्महता जन्मनी जन्मरञ्जनी। जननी जन्मभूश्चैव वेदशास्त्रप्रदर्शिनी। जगदम्बा जनित्री च जीवकारुण्यकारिणी। ज्ञातिदा जातिदा जाति ज्ञानदा ज्ञानगोचरा। ज्ञानमयी ज्ञानरूपा ईश्वरी ज्ञानविग्रहा। ज्ञानविज्ञानशालिनी जपा पुष्पसमष्टिता। जिनजैत्री जिनाधारा जपा कुसुमशोभिता। तीर्थङ्करी निराधारा जिनमाता जिनेश्वरी। अमलाम्बरधारिणी च विष्णुवर्धनमर्दिनी। शम्भुकोटिदुरादर्शा समुद्रकोटिगम्भीरा सूर्यकोटिप्रतीकाशा वायुकोटिमहाबला यमकोटिपराक्रमा कामकोटिफलप्रदा रतिकोटिसुलावण्या चक्रकोटिसुराज्यदा पृथ्वीकोटिक्षमाधारा पद्मकोटिनिभानना अग्निकोटिभयङ्करी श्रीकन्यका परमेश्वरी ईशानादिकचिच्छक्तिर्धनादाराधनप्रदा अणिमा प्राप्तिः तथा प्राकाम्यावशित्वा चैव ईशित्वा सिद्धिदायिनी महिमादिगुणैर्युक्ता अणिमाद्यष्टसिद्धिदा यवनाङ्गी जनादीना अजरा च जरावहा तारिणी त्रिगुणा तारा तारिका तुलसीनता त्रयी विद्या त्रयी मूर्तिस्त्रयज्ञा तुर्या तथा त्रिगुणेश्वरी त्रिविधा विश्वमाता त्रपावती तत्त्वज्ञा त्रिदशाराध्या त्रिमूर्तिजननी तथा त्वरा त्रिवर्णा त्रैलोक्या त्रिदिवालोकपावनी त्रिमूर्ति त्रिजननी चैव त्रिभुस्तारा तपस्विनी तरुणी तापसाराध्या तपोनिष्ठा तमोपहा तरुणा त्रिदिवेशाना तप्तकाञ्चनसन्निभा तापसी तारारूपिणी तरुणार्कप्रदायिनी तापज्ञी तर्किका तर्क विद्या विद्यास्वरूपिणी त्रिपुष्करा त्रिकालज्ञा त्रैलोक्यव्यापिनीश्वरी तापत्रयविनाशिनी तपःसिद्धिप्रदायिनी गुणाराध्या गुणातीता कुलीना कुलनन्दिनी तीर्थरूपा तीर्थकरी शोकदुःखविनाशिनी अदीनादीनवत्सला दीनानाथप्रियङ्करी दयात्मिका दयापूर्णा देवदानवपूजिता दक्षिणा दक्षिणाराध्या देवानां मोदकारिणी दाक्षायिनी देवसुता दुर्गा दुर्गतिनाशिनी घोराग्निदाहदमनी दुःखदुःस्वप्नवारिणी श्रीमती श्रीमयी श्रेष्ठा श्रीकरी श्रीविभावरी श्रीदा श्रीशा श्रीनिवासा परमानन्ददायिनी श्रीयुता श्रीमती माता धनदा दामिनी दया दान्ता धर्मदा शान्ता च दाडिमी कुसुमप्रभा धरणी धारणी धैर्या धैर्यदा धनशालिनी धनञ्जया धनाकारा धर्मा धात्री च धर्मिणी देदीप्यमाना धर्मिणी दुरावारा दुरा सदा नानारत्नविचित्राङ्गी नानाभरणमण्डिता नीरजास्या निरातङ्गा नवलावण्यसुन्दरी नमना निदिता नित्या निजा निर्णयसुन्दरी परमा च निर्विकारा निर्वैरा निखिला तथा प्रमदा प्रथमा प्राज्ञा सर्वपावनपावनी सर्वप्रिया सर्वव्रता पावना पापनाशिनी वास्यव्यंशभागा पूर्वा परञ्ज्योतिस्वरूपिणी परोक्षा पारगा कन्या परिशुद्धा पारगा परासिद्धिपरागतिः पशुपाशविमोचनी पद्मगन्धा च पद्माक्षी परब्रह्मस्वरूपिणी पद्मकेसरमन्दिरा परब्रह्मनिवासिनी परमानन्दमुदिता पूर्णपीठनिवासिनी परमेशी पृथ्वी चैव परचक्रनिवासिनी परावरा पराविद्या परमानन्ददायिनी वाग्रूपा वाग्मयी वाग्दा वाग्नेत्री वाग्विशारदा धीरूपा धीमयी धीरा धीदात्री धीविशारदा बृन्दारकबृन्दवन्द्या वैशबृन्दसहोदरी राजराजेश्वरार्चिता भक्तसर्वार्थसाधका फणिभूषा बाला पूजा प्राणरूपा प्रियं वदा भक्तिप्रिया भवाराध्या भवेशी भयनाशिनी भवेश्वरी भद्रमुखी भवमाता भवा तथा भट्टारिका भवागम्या भवकण्टकनाशिनी भवानन्दा भावनीया भूतपञ्चकवासिनी भगवती च भूदात्री भूतेशी भूतरूपिणी भूतस्सा भूतमाता च भूतज्ञा भवमोचनी भक्तशोकतमोहन्त्री भवभारविनाशिनी भूगोपचारकुशला धात्री च भूचरी तथा भीतिका भक्तिरम्या च भक्तानामिष्टदायिनी भक्तानुकम्पिनी भीमा भक्तानामार्तिनाशिनी भास्वरा भास्वती भीतिभास्वदुत्थानशालिनी भूतिता भूतिरूपा च भूतिका भुवनेश्वरी महाजिह्वा महादंशा मणिपूरनिवासिनी मानसी मानदा मान्या मनश्चक्षुरगोचरा महाकुण्डलिनी माता महाशत्रुविनाशिनी महामोहान्तकारज्ञा महामोक्षप्रदायिनी महाशक्तिर्महावीर्या महिषासुरमर्दिनी मधुरा च मेधा मेध्या महावैभववर्धिनी महाव्रता महामूर्ता मुक्तिकाम्यार्थसिद्धिदा महनीया माननीया महादुःखविनाशिनी। मुक्ताहारालतोपेता मत्तमातङ्गकामिनी महाघोरा मन्त्रमाता महाचोरभयापहा मालिनी च महासूक्ष्मा मकराकृतिकुण्डला महाप्रभा महाचिन्त्या महामन्त्रमहौषधिः मणिमण्डलमध्यस्था मणिमाला विराजिता मनोरमा महारूपा राज्ञी राजीवलोचना विद्यार्थिनी रमामाता विष्णुरूपा विनोदिनी वीरेश्वरी च वरदा विशालनयनोत्पला वीरसुता वीरवन्द्या विश्वभूवीरनन्दिनी विश्वेश्वरी विशालाक्षी विष्णुमाया विमोहिनी विख्याता विलसत्कचा ब्रह्मेशी ब्रह्मरूपिणी ब्रह्मविद्या च ब्रह्माणि विश्वा च विश्वरूपिणी विश्ववन्द्या विश्वशक्तिर्वीरा विचक्षणा तथा बाला बालिका बिन्दुस्सा विश्वपाशविमोचनी शिशुप्राया वैद्यविद्या शीला शीलप्रदायिनी क्षेत्राक्षेमङ्करी वैश्या आर्यवैश्यकुलेश्वरी कुसुमश्रेष्ठी सत्पुत्री कुसुमाम्बा कुमारिका बालनगरसम्पूज्या विरूपाक्षसहोदरी सर्वसिद्धेश्वराराध्या सर्वाभीष्टफलप्रदा सर्वदुःखप्रशमनी सर्वरक्षास्वरूपिणी विबुधा विष्णुसङ्कल्पा विज्ञानगणरूपिणी विचित्रिणी विष्णुपूज्या विष्णुमायाविलासिनी वैश्यदात्री वैश्यगोत्रा वैश्यगोत्रविवर्धिनी वैश्यभोजनसन्तुष्टा महासङ्कल्परूपिणी सन्ध्या विनोदिनी वेद्या सत्यज्ञानप्रबोधिनी विकाररहिता माता विजया विश्वसाक्षिणी तत्त्वज्ञा च तत्त्वाकारा तत्त्वमर्थस्वरूपिणी तपस्वाध्याय निरता तपस्वी जनसन्नुता विपुला विन्ध्यवासिनी नगरेश्वरमानिता कमलादेवी सम्पूज्या जनार्दनसुपूजिता वन्दिता वररूपा च मतिता मत्तकाशिनी माधवी मालिनी मान्या महापातकनाशिनी वरा च वरवर्णिनी वारिताकारवर्षिणी सत्कीर्तिगुणसम्पन्ना वैश्यलोकवशङ्करी तत्त्वासना तपोफला तरुणादित्यपाटला तन्त्रसारा तन्त्रमाता तपोलोकनिवासिनी तन्त्रसा तन्त्रसाक्षिणी तन्त्रमार्गप्रदर्शिनी सर्वसम्पत्तिजननी सत्पता सकलेष्टदा असमाना सामदेवी समर्हा सकलस्तुता सनकादिमुनिध्येया सर्वशास्त्रार्थगोचरा सदाशिवा समुत्तीर्णा सात्विका शान्तरूपिणी सर्ववेदान्तनिलया समया सर्वतोमुखी सहस्रतलपद्मस्सा सर्वचैतन्यरूपिणी सर्वदोषविनिर्मुक्ता सच्चिदानन्दरूपिणी सर्वविश्वम्भरा वेद्या सर्वज्ञानविशारदा विद्या विद्याकरी विद्या विद्या विद्यप्रबोधिनी विमला विभवा वेद्या विश्वस्ता विवितोज्ज्वला वीरहत्यप्रशमनी विनम्रजनपालिनी वीरमद्या विराट्रूपा वितन्त्रा विश्वनायिका विश्वम्भरा समाराध्या विक्रमा विश्वमङ्गला विनायकी च वासवी कन्यका परमेश्वरी नित्यकर्मफलप्रदा नित्यमङ्गलरूपिणी क्षेत्रपालसमर्चिता ग्रहपीडानिवारिणी क्षेमकारुण्यकारिणी रुद्रलक्षणधारिणी सर्वानन्दमयी भद्रा वैश्यसौख्यप्रदायिनी नित्यानन्दस्वरूपिणी वैश्यसम्पत्प्रदायिनी क्षेत्रज्येष्ठाचलस्थिता श्रीमन्त्रपुरवासिनी सौमङ्गल्यादिदेवता श्रीकन्यका परमेश्वरी। सहस्रनामकं स्तोत्रं वासव्यः यः पठेन्नरः पुत्रपौत्रमवाप्नोति सर्वसिद्धिं च विन्दति सर्वरोगप्रशमनं दीर्घायुष्यप्रदायकम् अनेन सदृशं स्तोत्रं न भूतं न भविष्यति। यं यं कामयते कामं तं तं प्राप्नोति निश्चितं तस्यैव भवति श्रद्धा कन्यका नाम कीर्तने। इति श्रीवासवी कन्यका परमेश्वरी सहस्रनामस्तोत्रं सम्पूर्णम्। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवी वासवाम्बा नमोऽस्तु ते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वरी। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वरी।